नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणं किष्किन्धाकाण्डं सप्तदश सर्गः। रामादिक्षेपः। ततः शरेणाभिहतः रामेण रणकर्कशः पपात सहसा वाली निकृत्त इव पादपः। सबूमौ न्यस्तसर्वाङ्गः तप्तकाञ्चनभूषणः अपतद्देवराजस्य मुक्तरश्मिरिव ध्वजः। तस्मिन् निपतिते भूमौ वानराणां गणेश्वरे नष्टचन्द्रमिव व्योम नव्यराजत मेदिनी। भूमौ निपतितस्यापि तस्य देहं महात्मनः न श्रीर्जहाति न प्राणाः न तेजो न पराक्रमः। शक्रदत्ता वरामाला काञ्चनी वज्रभूषिता ददार हरिमुख्यस्य प्राणांस्तेजश्रियं च सा। सतया मालया वीरः हैमया हरियूतपः सन्ध्यानुगतपर्यन्तः पयोदर इवाभवत्। तस्य माला च देहश्च मर्मगादी च यः शरः त्रिदेव रचिता लक्ष्मीः पतितस्यापि शोभते। तदस्त्रं तस्य वीरस्य स्वर्गमार्गप्रभावनं रामबाणासनोक्षिप्तम् आवहत् परमां गतिं। तं तथा पतितं सङ्के गदार्शिषमिवानलं बहुमान्य च तं वीरं वीक्षमाणं शनैरिव। ययातिमिव पुण्यान्ते देवलोकात् परिच्युतम् आदित्यमिव कालेन युगान्ते भुवि पातितं। महेन्द्रमिव दुर्दर्शं महेन्द्रमिव दुस्सहं महेन्द्रपुत्रं पतितं वालिनं हेममालिनं। व्यूढोरस्कं महाबाहुं दीप्तास्यं हरिलोचनं लक्ष्मणानुगतो रामः ददर्शोपससर्प च। तं दृष्ट्वा राघवं वाली लक्ष्मणं च महाबलम् अब्रवीत् प्रश्रितं वाक्यं परुषं धर्मसंहितं। त्वं नराधिपते पुत्रः प्रतितप्रियदर्शनः कुलीनसत्त्वसम्पन्नः तेजस्वी चरितव्रतः। पराङ्मुखवधं कृत्वा को नु प्राप्तस्त्वया गुणः यदहं युद्धसंरब्धः शरेणो रसिताडितः। रामः करुणवेदी च प्रजानां च हिते रतः सानुक्रोशो महोत्साहः समयज्ञो दृढव्रतः। इति ते सर्वभूतानि कथयन्ति यशो भुवि तमः शमः क्षमा धर्मः धृतिः सत्यं पराक्रमः। पार्थिवानां गुणा राजन् दण्डश्चाप्यपराधिषु तान् गुणान् सम्प्रदार्याहम् अग्र्यं चाभिजनं तव। तारया प्रतिषिद्धोऽपि सुग्रीवेण समागतः न मामन्येन संरब्धं प्रमत्तं योद्धुमर्हति। इति मे बुद्धिरुत्पन्ना बभूवा दर्शने तव न त्वां विनिहतात्मानं धर्मध्वजमधार्मिकं। जाने पापसमाचारं तृणैकूपमिवावृतं सतां वेषधरं पापं प्रच्छन्नमिव पावकं। नाहं त्वामभिजानामि धर्मच्छद्माभिसंवृतं विषये वा पुरे वा ते यदा नापकरोम्यहं। न च त्वामवजानेऽहं कस्मान्मां हंस्य किल्बिषं फलमूलाशनं नित्यं वानरं वनगोचरं। मामिका प्रतियुध्यन्तम् अन्येन च समागतं त्वं नराधिपते पुत्रः प्रतितप्रियदर्शनः। लिङ्गम् अप्यस्तिते राजन् दृश्यते धर्मसंहितं कक्षत्रियकुले जातः श्रुतवान् नष्टसंशयः धर्मलिङ्गप्रतिच्छन्नः
क्रूरं कर्म समाचरेत् रामराजकुले जातः धर्मवानिति विश्रुतः अभव्यो भव्यरूपेण किमर्थं परिधावसि सामदानं क्षमाधर्मः सत्यं धृति पराक्रमं पार्थिवानां गुणाराजन् दण्डश्चाप्यपराधिषु भयं वनचरा राम मृगामूलफलाशनाः एषा प्रकृतिरस्माकं पुरुषस्त्वं नरेश्वरः भूमिर्हिरण्यं रूप्यं च विग्रहे कारणानि च अत्र कस्ते वने लोभः मदीयेषु फलेषु वा नयच्छ विनयच्छोभौ निग्रहानुग्रहावपि राजवृत्तिरसङ्कीर्णाः नृपा कामवृत्तयः त्वं तु कामप्रधानश्च कोपनश्चानवस्थितः राजवृत्तैरसङ्कीर्णः शरासनपरायणः न तेस्त्यपचितिर्धर्मे नार्थे बुद्धिरवस्थिताम् इन्द्रियै कामवृत्तः सन् कृष्यसे मनुजेश्वर हत्वा बाणेन काकुस्थ मामिहानपराधिनं किं वक्ष्यसि सतां मध्ये कृत्वा कर्म जुगुप्सितं राजः ब्रह्मः गोघ्नः चोरप्राणिवधे रतः नास्तिकः परिवेत्ता च सर्वे निरयगामिनः शूचकच्च गदर्यच्च मिद्रग्नो गुरुतल्पकः लोकं पापात्मनामेते गच्छन्त्यत्र न संशयः अदार्यं चर्म मे सद्भिः रोमान्यस्ति च वर्जितम् अभक्ष्यानि च मांसानि त्वद्विधैर्धर्मचारिभिः पञ्चपञ्चनका भक्ष्याः ब्रह्मक्षत्रेण राघव शल्यगश्वाविदो गोदा शशकुर्मच्च पञ्चमः चर्म चास्ति समे राजन् न स्पृशन्ति मनीषिणः अभक्ष्यानि च मांसानि सोऽहं पञ्चनको हतः तारया वाक्यमुक्तोऽहं सत्यं सर्वज्ञया हितं तदतिक्रम्य मोहेन कालस्य वशमागतः त्वया नादेन काकुस्थ न सनाता वसुन्धरा प्रमदाशीलसम्पन्ना धूर्तेन पतिना यथा शठो नैकृतिकक्षूद्रः मिथ्याप्रश्रितमानसः कथं दशरथेन त्वं जातः पापो महात्मना छिन्नचारित्रकक्ष्येन सतां धर्मादिवर्तिना त्यक्तधर्माङ्कुशेनाहं निहतो रामहस्तिना अशुभं चाप्ययुक्तं च सतां चैव विगर्हितं भक्ष्यसे चेदृशं कृत्वा सद्भिः सह समागतः उदासीनेषु योऽस्मासु विक्रमस्ते प्रकाशितः अपकारिषु तं राजन् न हि पश्यामि विक्रमं दृश्यमानस्तु युध्येताः मया यदि नृपात्मज अद्य वैवस्वतं देवं पश्येस्त्वं निहतो मया त्वया दृश्येन तु रणे निहतोऽहं दुरासदः प्रसुप्तपन्नगेनेव नरपानवशं गतः मामेव यदि पूर्वं त्वं एतदर्थमचोदयः मैथिलीमहमेकाग्ना नव तव चानीतवान् भवेः सुग्रीवप्रियकामेन यत्कृतेऽस्मि हतस्त्वया कण्ठे बद्ध्वा प्रदद्यां ते अनिह्यदं रावणं रणे न्यस्तां सागरतो एव पाताले वापि मैथिलीम् आनयेयं तवादेशात् श्वेतामश्वतरीमिव युक्तं यत् प्राप्नुयात् राज्यं सुग्रीवस्वर्गदे मयि अयुक्तं यदधर्मेण त्वयाहं निहतो रणे काममेवं विदो लोकः कालेन विनियुज्यते क्षमं चेद् भवदा प्राप्तम् उत्तरं साधु चिन्त्यताम् इत्येवमुक्त्वा परिशुष्कवक्तरः शराभिगादाद् व्यथितो महात्मा
समीक्ष्य रामं रविसन्निकाशं तूष्णीबभूवामरराजसूनुः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे रामाधिक्षेपो नाम 17 सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।